लघुसिद्धान्त कौमुद्याः अभ्यास चर्चा वर्गे सर्वेषां स्वागतम्। एनाक्षर समाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहम् पाणिनीय प्रवेशाय लघु सिद्धांत कौमुदीम्। वेतनाभ्यासाः सन्ति सूत्रं सन्धिं योजयेत। ये वक्तुमिच्छन्ति हस्तमुन्नयन्तु। आह्वयामि उमा भगिनी। अस्तु भगिनी, श्रूयते वा? श्रूयते। प्रा प्लस् रुज्यते प्रार्जते उपसर्ग उपसर्गादृति धातौ इति विधिसूत्रमस्ति। सूत्रार्थम् अकारान्त उपसर्गात् ऋकारादि धातोः परे पूर्वपरयोः वृद्धिः एकादेशः भवति। प्र प्लस् आ प्लस् रुज्यते आ प्लस् रु अर् गुणे प्राप्ते तस्य अपवादः वृद्धिः भवति। अकार ऋकारयोः स्थाने आर् इति आदेशः भवति। रपरः आकारः अन्तिमरूपम् प्रार्जते। वृद्धिः तु आकारः एव, रपरः इत्यनेन रपरः भवति। प्रार्जते प्रार्जते। सो उपसर्गात् ऋतिधातु इत्यनेन वृद्धिः एकादेशः भवति। आकारः उरण् रपरः इत्यनेन रपरः भवति। प्रारञ्जते कमला शेषाद्रि भगिनि। नमस्ते मैम। नमस्ते। प्र ऊहः एत्येधत्युत्सु इति सूत्रेण अकार उकारयो स्थाने औकारः भवति। सो फाइनल इज प्रौहः। सो हियर द ऊह, इट इज अ ऊह शब्द, इट इज नॉट ऊट। ओके, सो इट इज बाय प्रादु होढो ढेशेषु इहा वृद्धिः। सो प्रौहः। ओके पृष्ट प्लस ऊहः विश्व प्लस ऊहः, बट इट्स सिमिलर बट इट इज डिफरेंस इज देयर हियर इट इज ऊह शब्द। ओके, देयर इट इज when we learn about the shabda prakarana and all, we will know it, but for time being we can just know here it is uha shabda. Okay, the one way to know here is for the oot, that is vishwa plus uha, all that, there has to be a upapada. Like for example, we have vishwa, like vishwam, vishwa plus uha, there vishwa. Like there prashta plus uha, there the prashta is the upapada, there has to be a karma pada. Here pra is just the upasarga, there is no karma pada here. So wherever the karma pada comes, there only oot comes. Okay. here it is the uha shabda. Okay, we'll know when we learn the further idea, but here we just know that it is a uha shabda, and here we get the vriddhi by pradu hodo desheshesu. Okay. Okay, thank you. Thank you. Mahalakshmi Bhagini. Namaste Bhagini. Namaste. Pravastata vatsatara kambala vasanarna dashana namrine vartikena.
अकार ऋकारयोः एकपरयोः वृद्धिः भवति रपरः आकारः भवति अन्तिमरूपं प्रार्णम् प्रार्णम् समीचीनम् प्रवत्सदर कम्बल दशनार्णाम् ऋणे इत्यनेन वार्तिकेन वृद्धिः भवति स्वाकारः पुरन्रपरः इत्यनेन रपरः भवति प्रार्णम् धन्यवादः धन्यवादः गणेशन् महोदय नमस्ते भगिनि नमस्ते नमस्ते श्रूयते वा आं श्रूयते प्राप्स एति एत् एत् युत्सु इति वार्तिकेन सूत्रेण सूत्रेण अवर्णात् ए जादोः एति एत् एतयोः ऊटि च परे वृद्धिः इति सूत्रस्य अर्थः तत्र प्र इति प्र इति पदस्य अकारः एकारः समीपे अस्ति अकारः एकारयोः ऐकारः वृद्धिः एकादेशः भवति अतः प्र प्लस् ऐ प्लस् सारि नाट् प्र इपृ इपृ प्लस् ऐ प्लस् ति इपृ प्लस् अ प्लस् ए टि बिकम्स् इपृ ऐ टि सो फैनलि बिकम्स् प्रै टि इत्यनेन वृद्धि इत्यनेन वृद्धिः अवर्णात् एजादि इण् धातु एजादि इण् धातुः परे और् एध् अण्ड् ऊट् परे वृद्धिः भवति सुप्र ऐ सि प्रैति प्र प्लस् एति प्रैति ओके धन्यवादः प्रवीणा भगिनी You have to unmute yourself. Namaste. Namaste. Pra plus ikshana. Ikshanam. Ikshanam. Adguno achi pare utsarga sutram idam. Avarnat achi pare gunaha adeshah ekadesha. Guna ekadesha. Prekshanam. हा समीचीनं गुणः सो अवर्णात् अचिपरे आद्गुणः इत्यनेन अवर्णात् अचिपरे गुणः भवति प्रेक्षणं प्रशिक्षणं प्रेक्षणं समीचीनं धन्यवादः राधिका कृष्णन् नमस्ते नमस्ते प्र प्र उदेति आद्गुणः इत्यनेन सूत्रेण अवर्णात् अचिपरे पूर्वपरयोः एकः गुणः आदेशः भवति अ प्लस् उ इस् इक्वल् टु ओ प्र प्लस् उदेति प्रोदेति समीचीनम् आद्गुणः इत्यनेन गुणः आदेश एकादेशः भवति ओकारः सो प्रोदेति अकार उकारयोः स्थाने ओकारः भवति ओकारः प्रोदेति समीचीनम् शिखर गौर महोदय शिवसुब्रह्मण्यन् महोदय अस्ति अस्मि अस्मि अस्तु वदतु प्र धन् हृदनोति अत्र उपसर्गादृति धातौ अनेन सूत्रेण अ परे रि अस्ति अत्र
वृद्धि आदेश भवति प्राप्नोति भवति समीचीनम् उपसर्गार्थे धातु इत्यनेन वृद्धिः आकारः वृद्धिः रपरः भवति प्रार्थनोति शिवसुब्रह्मण्यं महोदय प्र प्लस एदते प्रैदते एत्येदि मुक्सुः एत्येदो चूट्सुः इति सूत्रेण पूर्वपरयोः अकार एकारयोः ऐकारः वृद्धिः एकादेशः भवति प्रैदते एत्येधत्युत्सु एधति एति एधति एत्येधत्युत्सु इत्यनेन वृद्धिः भवति सो प्रैधते समीचीनम् सुन्दरी भगिनि सुन्दरी सिद्धार्थ अन्म्यूट् योरसेल्फ सरिता जोशी श्रूयते वा भगिनि आम् श्रूयते अत्र प्र उपसर्गः नास्ति इत्यनेन तत्र तत्र सवर्णदीर्घसन्धिः भवति इति मन्ये प्र अधिक आचार्यः प्राचार्यः समीचीनम् अतः सवर्णे दीर्घः इत्यनेन दीर्घः भवति सवर्णदीर्घः प्राचार्यः वासुदेवन महोदय अन्म्यूट प्रायोगः ऋच्छति प्रायोगः ऋच्छति उपसर्गात् ऋदि उपसर्गात् ऋदि सूत्रेण प्रा उपसर्गात् उपसर्गात् ऋदि इति सूत्रेण ऋदि धातौ उपसर्गात् ऋदि धातौ धातौ इति सूत्रेण प्रायोगः ऋच्छति ऋच्छन्ति भवति प्रार्च्छन्ति प्रार्च्छन्ति आकारः वृद्धिः आकारः वृद्धिः पुरण्ड्रपरः इति स्वीकृत्य रापरः आर् प्रार्च्छन्ति प्रार्च्छन्ति उपसर्गात् ऋति धातु इत्यनेन वृद्धिः आकारः रपरः भवति प्रार्च्छन्ति प्रार्च्छन्ति धन्यवादः अग्रिमः अभ्यासः अस्ति सूत्रं सन्धिं विभजत उमा भगिनी अस्तु भगिनि सन्त्यत्रैवेति सन्त्यत्रैवेति चत्वारि पदानि सन्ति सन्ति अत्र एव इति सन्ति अत्र इको यणचि अस्ति इकः स्थानि अच्च परे यणादेशः अत्र एव वृद्धिरेचि अकार एकारयोः स्थाने एकादेशः एव इति एव दट् इस् वेति आद्गुणः भवति अकार इकारयोः स्थाने एकारदेशः समीचीनं प्रथमं सन्त्यत्र अत्र इकोणचि इत्यनेन यकारादेशस्थाने इकारः सन्ति च तत्रैव अत्रैव अत्रैव इत्यत्र ऐकारादेशस्थाने अकार एकारो अत्र वृद्धिरेचि इत्यनेन सो अत्र प्लस् एव एवेति इत्यत्र
एकार आदेशः अस्ति तस्य स्थानिनौ अकारे एकारौ आद्गुणः इत्यनेन सो सन्ति अत्र एव इति ओके सन्त्यत्रैवेति दीपा शंकर अन्म्यूट कृत्वा वदतु दीपा शंकर नमस्ते श्रूयते वा नमस्ते हाँ श्रूयते प्रत्येत्योवाच अत्र प्रति प्लस एति प्लस उवाच इति त्रीणि पदानि सन्ति प्रति प्लस एति अत्र एत्येधत्युत्सु इति सूत्रेण यणसन्धि भवति तत्पर्यन्तं एति प्लस उवाच अत्र अपि एकनिमिषं प्रति प्लस एति इत्यत्र कः सन्धिः यणसन्धि सूत्रं सूत्रं एत्येधत्युत्सु सामान्यम् इको यणसन्धि इको णचि एव इको एणचि ओके ओके तत्पर्यन्तं एति प्लस् उवाच अत्र आद्गुणः इति सूत्रेण ओकार आदेशः भवति एति इत्युक्ते इफ् इट् इस् एति प्लस् उवाच देन् इट् वुड् बि एत्युवाच बै यणसन्धि इट् वुड् बि एत्युवाच बट् अत्र किमस्ति एत्योवाच ओके सो ओकारस्य स्थानिनौ कौ भवतः ओकारस्य अकार प्लस् उकार रैट् अकार प्लस् उकार बिकम्स् ओकार ओकार करेक्ट् सो दट्स् वै ऐ पुट् आद्गुणः ऐ पुट् दट्स् फैन् बट् वाट् डू यू गेट् द टु वर्ड्स् एति प्लस् उवाच प्रत्येत्योवाच इट् इस् नाट् एति एत्य उवाच यु गेट् एत्योवाच ओके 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 नौ ऐ गेट् इट् द सूत्र इस् फैन् आद्गुणः द गुण इट्स् गुणम् ओन्लि बट् एत्य प्लस् उवाच बिकास् अवर्णात् आद्गुणः रे सवर्णात् अचिकरे गुणः otherwise it would have become eco energy again if it is ikara then it will become yet yuvach but yeah, here yeah. we have yet okar okay yeah yeah got it thank you so pratyeti satra eco energy janena yakara adesha sthaninau ikara ukaro so prati sorry ikara ekaro प्रति प्लस् एति एत्योवाच तत्र ओकारादेशः अस्ति तस्य स्थानिनौ अकार उकारौ एत्य प्लस् उवाच ओके सो प्रति प्लस् एत्य प्लस् उवाच कमला शेषाद्रि भगिन् नमस्ते मम अथैता ऊचतुः अथ एतौ ऊचतुः अथ एंड एतौ विल बी वृद्धि रेचि आ प्लस ए विल बी ऐ एंड औ प्लस उ इज अयादि एचोयवायावः औ प्लस् उ दट् औ एण्ड् उ विल् बि रीप्लेस्ड् वित् आव् करेक्ट् ओके सो आव् आदेशस्य स्थानी कः औकारः ओके सो औ प्लस् ऊचतुः सो हियर् वृद्धिरेचि इत्यनेन ऐकारादेशस्थानी अकारे एकारो अथ प्लस् एता एता ऊचतुः
आव इति अस्ति आदेशः तस्य स्थाने औकारः अथ प्लस एतौ प्लस उच्चतुः सो वी हैव अथ प्लस एतौ प्लस उच्चतुः ओके धन्यवादः लक्ष्मी नारायणन महोदय नमस्ते भगिनी नमस्ते अश्यर्नार्णम् आद्गुणः इत्यनेन सूत्रेण अरादेशस्य स्थानी स्थानिनौ अकारो ऋकारो पश्य पश्य प्लस ऋणार्णम् पुनः प्रवत्सरकम्बल वसनार्ण दशानां ऋणे इत्यनेन वार्तिकेन आरादेशस्य स्थानिनौ अकार ऋकारौ पश्य ऋण ऋणम् समीचीनम् सो आर् आर् इत्यस्ति आद्गुणः इत्यनेन सो यू केन् डू इट् लैक् फस्ट् यु केन् डू पश्य प्लस् ऋण अण्ड् देन् पश्यर्ण प्लस् ऋणं दट् डे आल्सो यु केन् डू आर् ऋणार्णम् आल्सो यु केन् डू सेपरेट्लि पश्य प्लस् ऋणार्णं देन् प्रवत्सतर कम्बल वसनार्ण दशानां ऋणे इति वार्तिकेन ऋणशब्दस्य ऋणशब्दे परे वृद्धिः ओके सो पश्य प्लस् ऋण प्लस् ऋणम् पश्य प्लस् ऋण प्लस् ऋणम् धन्यवादः एम् पि बालसुब्रह्मण्यन् महोदय नमस्कारः भगिनि प्रौढयुत्तरम् प्रौढ्युत्तरं प्रौढी उत्तरम् इको एणचि इति इकस्थाने अचिपरे यण् आदेशः भवति तदा प्रौढ्युत्तरं भवति यकारस्य यण् आदेशस्य प्रौढी उत्तरम् प्रौढी प्लस् उत्तरम् उत्तमं यकारादेशस्य इकोणच् इत्यनेन यकारादेशस्थाने इकारः प्रौढी प्लस् उत्तरम् धन्यवादः मेम् एक्स्क्यूस् मी मेम् यस् इन् दिस् वी कान्ट् हाव् प्र प्लस् ऊढी दट् अकार्डिङ्ग् टु दट् वार्तिकं प्र प्लस् ऊढी आल्सो विल् नाट् कम् दट् आल्सो कमिङ्ग् या या दट् आल्सो कमिङ्ग् या ओके सो या So, proudhi but then, itra, but then madam, yes, there will be a visarga, no? Pra plus udhi if we do, there will be a visarga, no? But it's samasa. So, in samasa, that visarga okay. goes away. Okay. Okay. So, proudhi plus uttaram. And proudhi, how do we get proudhi? Pradu hodho desheshu. Ityanena vidhihi bhavati. So, pra plus udhi plus uttara. Okay. Mahalakshmi Bhagini. Mahalakshmi Bhagini, you have can mute. उप एति असौ ऐश्वर्याय एव उप एतेदत्युत्सु इति सूत्रेण अकार एकारयोः ऐकारः भवति उप इति असौ अत्र यण् सन्धि इकार इकारस्य स्थाने
यकारः आदेशः भवति असौ ऐश्वर्याय असावैश्वर्याय तत् कथं भवति असौ अयादिसन्धिः भवति औकारस्य स्थाने आवादेशस्य स्थानी किं स्थानिकः औकारः असौ प्लस् ऐश्वर्याय वृद्धिरेचि इति वृद्धिसन्धिः भवति ऐश्वर्याय एव स्थानीय अकार एकार ओके समीचीनं सो फस्ट् वी हाव् उपैति उपैति एक सन्देहः अस्ति प्र प्लस् एति उपसर्गाधृति धातु उपसर्गम् अस्ति धातुः अपि अस्ति उपसर्गाधृति धातु अपि भवितुम् अर्हति वा प्र प्लस् उदेति प्र प्लस् एति उपसर्ग ऋति धातु परे द व्हाट इज द निमित्तम देन द उपसर्ग अकार उपसर्गात ऋकारादि धातु परे इट इज इट हैज बी फॉलोड बाय ऋकारादि धातु लाइक इन प्र प्लस इच्छति प्र प्लस रुध्नोति वी सॉ नो सो लाइक दैट अवगतम धन्यवाद तो उपैति हियर उपैति तत्र एत् एधत् युच्युत् इत्यनेन वृद्धिः सो उप प्लस् एति देन् उपेत्यसौ सो यकारादेशस्थानि इकार अकारौ सो उपेति प्लस् असौ असावैश्वर्य तत्र एचोयवायवः इत्यनेन आव् आदेशस्थानि औकारः देन् ऐश्वर्यायैव तत्र ऐकारादेशस्थानि वृद्धिरेति इत्यनेन अकार एकारौ ओके सो तत्र एतत् दिस् इस् मिस्ड् औट् यु केन् रैस् दट् उपैति तत्र एत्यधत्यूतु अप्लैस् इट्स् मिस्ड् औट् हियर् यु केन् रैट् इट् हेस् टु बि रिटन् ओके सो उपे फस्ट् एत्यधत्यूत्सु देन् एचोयवायावः इकोयणचि असाव् आव् इत्यत्र एचोयवायावः देन् ऐश्वर्यायैव ऐकार तत्र वृद्धिरेचि सो उपै उप आक्चुलि इट् इस् उप प्लस् एति प्लस् ऐश्वर्याय प्लस् एव ओके दट् वन् दट् फस्ट् थिङ्ग् इस् मिस्ट् औट् तो द अभ्यासः समाप्ताः प्रश्नाः सन्ति चेत् पश्यामः मीनिङ्ग् आफ् एत्य सम्बडि आस्ट् एति एति इस् इण् गतौ एति इस् गच्छति लैक् देट् सो एत्य प्राब्लि इट् इस् ल्यप् प्रत्यय गत्वा ल्यप् विल् नाट् कम् I will check, I'll let you know. Yeah, I'm not sure. Ma'am? Yes? Ma'am, when we have a sandhi because of the vartikam, should we mention the vartikam and also say that it is vriddhi sandhi? No, no. Just mention of the Vartikam is fine. Okay. That's enough. So, mention what Vartikam and what Karya that happens. For example, you can say, like, Upasargadriti Dhatu Ityanena Vriddhihi Bhavati. Okay, what Karyam happens that you have to mention. What, like, no need to mention the Sandhi. I mean, mention the Sutra. Okay. Okay, thank you, ma'am. भगिनि ल्यप् इति एत्य इन् धातोः ल्यप् प्रत्यय ल्यप् ओके बट् यूश्वलि ल्यप्
ल्यप कम्स ओनली व्हेन देयर इज इदर राइट उपसर्ग फॉर एग्जांपल आगत्य प्रक्षाल्य एंड ऑल दैट एति देयर इज नो उपसर्ग सो नॉट श्योर हाउ दैट ल्यप कम्स एंड ऑल विल चेक विद भगिनी नॉट श्योर विल चेक हां उपैति इत्येव प्रश्नः अस्ति उपैति वा उपैति वा इति द बै एति यदि चूचु वी हैव वृद्धि एंड द फॉर्म इज उपैति सो वी हैव वृद्धि राइट सो उपैति देयर इज अ क्वेश्चन रिगार्डिंग द द्वित्व ऑफ रेफा विल वी हैव टू कंफर्म आई मीन आस्क सौम्या भगिनी फॉर दिस फॉर अ डिटेल्ड एक्सप्लेनेशन फॉर दिस यू कैन प्रॉब्ली ईमेल इट टू हर शी विल बी explaining the thing. As far as I know, probably by the prayoga, it's always said that prayoga sharanaha vyakaranaha. So I have the vyakaranam, the whole process is, the prayoga is the, we take refuge in the prayoga. I mean, the prayoga is the adhara for, we try to give samadhana for any shabda based on the prayoga. Probably there is no dvitva for the repha in the prayoga. So we don't, even though it's possible, theoretically, by anachita achasparasa yaraha, that repha is there. The possibly we could do, but probably because we don't see it in prayoga, we don't do the dvitva for the repha. As far as I know, I can say that. But a detailed, can please mail Soumya Bhagini and she'll be clarifying. Okay. So, we'll wind up. Enakshara samamnaya madhigamya maheshwarat krishnam vyakaranam proktam tasmai paninaye namaha वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नत्वा सरस्वतीं देवीं शुद्धां गुण्यां परोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीं धन्यवादाः